ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विद्युसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकः महेश्वरम्। असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावः भयं चाभयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विदाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोकः इमाः प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावः समन्विताः। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशायाम्यात्मभावस्तः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आहुस्त्वां ऋषयः सर्वे देवर्षीणार्दधस्तथा आसितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तं विदुर्देवा न दानवाः। स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमा। भूतभावनभूतेश देवदेव जगत्पते। वक्तुमर्हस्तशेषेण दिव्या ह्यात्मविभूतयः। याभिर्विभूतिर्भिर्लोकान् इमां स्वं व्याप्य तिष्ठसि। कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन्। केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यन्तः कुरु श्रेष्ठ नास्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूतशयस्थितः। अहमादिश्य मध्यं च भूतानामन्त एव च।
आदित्यानामहं विष्णुः ज्योतिषां रविसंशुनान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो रक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोधसां मम मुखं मां विद्धि पार्थः बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरमामत्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्गवृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैक्षमसस्त्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिशम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमाश्चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगोन्द्रोऽहं वैतानेतश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहम् जशानां मकरश्चास्मि श्रोतासामस्मि जाह्नवी सर्गाणामन्तिरस्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालः दाताः विक्षतो मुखः मृत्युसर्वहरक्षाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीशाक्षनारीणां स्मृतिर्मोदः द्युतिक्षमा बृहस्तां तथा साम्नां गायत्री स्कन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुरुमाकरः द्यूतं चलयतास्मि तेजस्तोजस्मिनामहं जोऽस्मि व्यवयस्योऽस्मि स्त्वं स्ववस्तमहम् ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामद्युसंन्यासः कवीनामुषयः कविः दण्डो दमयतास्मि नीतिरास्मि जिजीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजः तदहमर्जुन न तदस्ति विनस्त्यास्तात् मया भूतचराचरम्
नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तूर्देशतः प्रोक्तः विभूतिर्तेऽस्तिवतो मया। यद्यद्विभूतिमत्सत्त्वं श्रीमद्विज्जते वा तत्तदेवावगच्छत्वं मम तेजोशसमभव। अभवा बहूनैतेन किं ज्ञातेन तवार्जुन। विष्टुभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः।